ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇಂತಹ ಸೋಮವಾರ ತುಂಬಾ ವರ್ಷಗಳ ನಂತರ ಬಂದಿದೆ. ಯಾಕಂದ್ರೆ ಇವತ್ತು 3 ಶಕ್ತಿಶಾಲಿ ಯೋಗಗಳು ಸೋಮವಾರದ ದಿನ ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಸಾಮಾನ್ಯವಾಗಿ ಒಂದು ದಿನಕ್ಕೆ 1 ಅಥವಾ 2 ಯೋಗಗಳು ಬರ್ತವೆ. ಆದರೆ ಇವತ್ತು 3 ಯೋಗಗಳು ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಆ 3 ಯೋಗಗಳ ಹೆಸರು ಸಿದ್ಧಿಯೋಗ, ಸಾಧ್ಯಯೋಗ ಮತ್ತು ಶುಭಯೋಗ. ಈ ದಿನದ ಇನ್ನೊಂದು ವಿಶೇಷತೆ ಅಂದ್ರೆ ಇವತ್ತು ಅಷ್ಟಮಿ ತಿಥಿಯೂ ಇದೆ. ಅಷ್ಟಮಿ ತಿಥಿ ಪಾರ್ವತಿ ತಾಯಿಯನ್ನು ಆರಾಧಿಸುವ ತಿಥಿ ಮತ್ತು ಸೋಮವಾರ ಶಿವದೇವರನ್ನು ಆರಾಧಿಸುವ ದಿನ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಶ್ರೀ ಶಂಕರ ಪಾರ್ವತಿ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಜೀವನದಲ್ಲಿ ಕಷ್ಟಗಳೇ ಬರುವುದಿಲ್ಲ, ಮನದಾಸೆಗಳು ಈಡೇರ್ತವೆ, ಅಸಾಧ್ಯ ಅನ್ನಿಸುವ ಕೆಲಸವೂ ಸಾಧ್ಯವಾಗ್ತದೆ, ಸಮಸ್ತ ಸನ್ಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ, ಸುಖ ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ನವಗ್ರಹ ದೋಷ ಪರಿಹಾರವಾಗ್ತದೆ ಮತ್ತು ಮೃತ್ಯುಕಂಟಕವೂ ದೂರವಾಗ್ತದೆ. ನೀವು ಶಿವದೇವರ ಕತ್ತಿನಲ್ಲಿ ಬುರುಡೆಗಳ ಮಾಲೆಯನ್ನು ನೋಡಿರ್ಬೋದು. ಈ ಬುರುಡೆಗಳು ಆದಿಶಕ್ತಿ ತಾಯಿ ಮನುಷ್ಯ ಜನ್ಮ ತೆಗೆದುಕೊಂಡಾಗ ಆ ಜನ್ಮಗಳ ಬುರುಡೆಗಳು. ಆದಿಶಕ್ತಿ ತಾಯಿ ಪಾರ್ವತಿ ತಾಯಿಯ ಜನ್ಮ ತೆಗೆದುಕೊಳ್ಳುವ ಮೊದಲು ಹಲವಾರು ಮನುಷ್ಯ ಜನ್ಮಗಳನ್ನು ತೆಗೆದುಕೊಂಡಿದ್ರು. ಆದ್ರೆ ಆ ಜನ್ಮಗಳಲ್ಲಿ ಆದಿಶಕ್ತಿ ತಾಯಿ ಶಿವದೇವರನ್ನು ಸೇರ್ಲಿಕ್ಕೆ ಆಗಿರ್ಲಿಲ್ಲ. ಹಾಗಾಗಿ ಆ ಎಲ್ಲಾ ಜನ್ಮಗಳ ಬುರುಡೆಗಳ ಮಾಲೆಯನ್ನು ಶಿವದೇವರು ತಮ್ಮ ಕತ್ತಿನಲ್ಲಿ ಧರಿಸಿದ್ದರು. ಪಾರ್ವತಿ ತಾಯಿಯನ್ನು ವಿವಾಹವಾದ ನಂತರ ಶಿವದೇವರು ಆ ಮಾಲೆಗಳನ್ನು ತಮ್ಮ ಕತ್ತಿನಿಂದ ತೆಗೆದರು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಈಗ ಯಾವ ಮಾಸ ನಡೆಯುತ್ತಿದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಎ ಚೈತ್ರ ಮಾಸ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶಶಿವಲ್ಲಿ. ಶಶಿವಲ್ಲಿಯವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಶಿವದೇವರು ಹಾಕಿದ ಬುರುಡೆಗಳ ಮಾಲೆಯಲ್ಲಿ ಎಷ್ಟು ಬುರುಡೆಗಳಿದ್ದವು? A 107, B 108, C 109, D 110. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಶಂಕರ ಪಾರ್ವತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಶಂಕರ ಪಾರ್ವತಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನಮಃ ಶಿವಾಭ್ಯಾಂ ಅತಿಸುಂದರಾಭ್ಯಾಂ ಅತ್ಯಂತಮಾಸಕ್ತ ಹೃದಂಬುಜಾಭ್ಯಾಂ ಅಶೇಷಲೋಕೈಕಹಿತಂಕರಾಭ್ಯಾಂ ನಮೋ ನಮಃ ಶಂಕರ ಪಾರ್ವತೀಭ್ಯಾಂ. ನಮಃ ಶಿವಾಭ್ಯಾಂ ಅತಿಸುಂದರಾಭ್ಯಾಂ ಅತ್ಯಂತಮಾಸಕ್ತ ಹೃದಂಬುಜಾಭ್ಯಾಂ ಅಶೇಷಲೋಕೈಕಹಿತಂಕರಾಭ್ಯಾಂ ನಮೋ ನಮಃ ಶಂಕರ ಪಾರ್ವತೀಭ್ಯಾಂ. ನಮಃ ಶಿವಾಭ್ಯಾಂ ಅತಿಸುಂದರಾಭ್ಯಾಂ ಅತ್ಯಂತಮಾಸಕ್ತ ಹೃದಂಬುಜಾಭ್ಯಾಂ ಅಶೇಷಲೋಕೈಕಹಿತಂಕರಾಭ್ಯಾಂ ನಮೋ ನಮಃ ಶಂಕರ ಪಾರ್ವತೀಭ್ಯಾಂ. ನಮಃ ಶಿವಾಭ್ಯಾಂ ಅತಿಸುಂದರಾಭ್ಯಾಂ ಅತ್ಯಂತಮಾಸಕ್ತ ಹೃದಂಬುಜಾಭ್ಯಾಂ ಅಶೇಷಲೋಕೈಕಹಿತಂಕರಾಭ್ಯಾಂ ನಮೋ ನಮಃ ಶಂಕರ ಪಾರ್ವತೀಭ್ಯಾಂ. ನಮಃ ಶಿವಾಭ್ಯಾಂ ಅತಿಸುಂದರಾಭ್ಯಾಂ ಅತ್ಯಂತಮಾಸಕ್ತ ಹೃದಂಬುಜಾಭ್ಯಾಂ ಅಶೇಷಲೋಕೈಕಹಿತಂಕರಾಭ್ಯಾಂ ನಮೋ ನಮಃ ಶಂಕರ ಪಾರ್ವತೀಭ್ಯಾಂ. ನಮಃ ಶಿವಾಭ್ಯಾಂ ಅತಿಸುಂದರಾಭ್ಯಾಂ ಅತ್ಯಂತಮಾಸಕ್ತ ಹೃದಂಬುಜಾಭ್ಯಾಂ ಅಶೇಷಲೋಕೈಕಹಿತಂಕರಾಭ್ಯಾಂ ನಮೋ ನಮಃ ಶಂಕರ ಪಾರ್ವತೀಭ್ಯಾಂ. ನಮಃ ಶಿವಾಭ್ಯಾಂ ಅತಿಸುಂದರಾಭ್ಯಾಂ ಅತ್ಯಂತಮಾಸಕ್ತ ಹೃದಂಬುಜಾಭ್ಯಾಂ ಅಶೇಷಲೋಕೈಕಹಿತಂಕರಾಭ್ಯಾಂ ನಮೋ ನಮಃ ಶಂಕರ ಪಾರ್ವತೀಭ್ಯಾಂ. ನಮಃ ಶಿವಾಭ್ಯಾಂ ಅತಿಸುಂದರಾಭ್ಯಾಂ ಅತ್ಯಂತಮಾಸಕ್ತ ಹೃದಂಬುಜಾಭ್ಯಾಂ. अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम्। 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 अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् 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 अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम्। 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 अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् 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 अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम्। अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् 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 अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। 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 नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां।